हिगोंसेः पुरुषं जगतो शिवेन वचसा त्वा गिरिशाच्छा वदामसे यदा नः सर्वमिज्जगदयक्ष्मगों समना असतो अद्य वोचतिवक्ता प्रथमो देव्याभिषको अहेगुश्च सर्वान्जम्भयन् सर्वाश्च यातु धान्यः असौव्यस्ताम्रो अरुणवतभ्रुश्च मङ्गलः ये चेमागं रुद्राभितो दिक्षुश्रुता सहस्रसो वैशाखं हेडयेमहे असव्योपसर्पतिनीलग्रीवो विलोहितः उतैनं गोपादृशन्नदृशन्नतहार्यः उतैनं विश्वाभूतानि सदृष्टो मृडयातनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अधो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वभयोरात्रियोर्ज्याम् याश्च देहस्तैषवः पराता भगवो वप अवतद्यधनस्त्वगो सहस्राक्षशुते शुधे निशीर्यशल्यानां मुखा शिवो नः सुमना भव वेद्यन्तरः कपर्दिनो विशल्यो बाणभागं वत अने सन्नस्येष वा आभुरस्य निषङ्गतिः या ते हेतर्मेढुष्टमहस्ते बभूवते धनुः तयास्मान्।